दशमस्कन्धः अथाशीतितमोऽध्यायः 80th chapter रागं भाग्यश्री राजोवाच भगवन्यानि च अन्यानि मुकुन्दस्य महात्मनः वीर्याणि अनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो को न श्रुत्वा सकृद्ब्रह्मण्य उत्तमश्लोकसत्कथाः विरमेद विशेषज्ञो विषन्नः काममार्गणैः सावाज्ञया तस्य गुणान् गृणीते करौ च तत्कर्म करो मनश्च स्मरेत् वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथा सकर्णः शिरस्तदस्योभयलिङ्गमानमेतदेव यत् पश्यति तद्दिचक्षुः अङ्गानि विष्णोरथ तज्जनानां पादोदकं यानि भजन्ति नित्यम् सूत उवाच विष्णुरादेव सम्पृष्टः भगवान् बादरायणिः वासुदेवे भगवती निमग्नहृदयो ब्रवीत् श्रीशुक उवाच कृष्णस्य कश्चित् ब्राह्मणो ब्रह्मवित्तमः विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः यदृच्छयोपपन्नेन वर्तमानो गृहाश्रमे तस्य भार्या कुचैलस्य शुक्षामा च तथा विदा पतिव्रता पतिव्रागम्लायता वदनेन सा दरिद्रासीदमाना सा वेपमाना विगम्य च ननु ब्रह्मण् भगवतः सखा साक्षात् श्रियः पतिः ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वदर्शवः तम् उपैति महाभाग साधूनां च परायणम् दास्यति द्रविणं भूरि सीदते ते कुटुम्बिने आस्ते दुनाद्वारवत्यां भोजवृष्टि अन्धकेश्वरः स्मरतः पादकमलम् आत्मानम् अपि यच्छति किम् गामान् भजतः नाद्यभीष्टा जगद्गुरुः स एवं भार्यया विप्रः बहुशः प्रार्थितो मृदु अयं हि परमो लाभ उत्तम श्लोकदर्शनम् इति सञ्चिन्त्य मनसा गमनाय मतिं ददे अपि अस्त्युपायनं किञ्चित् गृहे कल्याणि दीयतां याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् शैलखण्डेन तान् बद्ध्वा वक्त्रे पादादुपायनं सदा नादाय विप्राग्र्यः प्रययौ द्वारकां किल कृष्णसन्दर्शनं मह्यं कथं स्यात् इति चिन्तयन् त्रीणि गुल्माय तिस्रकक्षाश्च सद्विजः विप्रोगम्यान्तकरुष्टीनां गृहेषु अच्युतधर्मिणां गृहं द्वयष्टसहस्राणां महिषीणां हरेद्विजः विवेशैकतमं श्रीमते ब्रह्मानन्दं गतो यथा तं विलोक्य अच्युतो दूरात् प्रिया पर्यङ्कमास्थितः सहस उत्थाय चाभ्येत्य दोभ्यः पर्यग्रहीन्मुदा सख्युः प्रियस्य विप्रशेखे अङ्गसङ्गाति निर्वृतः प्रीतो व्यमुञ्जन् अभ्यन्दो न नेत्राभ्यां पुष्करेक्षणः अतोपवेश्य पर्यङ्के सख्युः समर्हणम् उपहृत्यावनिज्यास्य पादोपादावने जनीये अग्रहीचिरसा राजन् भगवान् लोकपावनः व्यलिम्पद्यगन्धेन चन्दना गुरुकुङ्कुमैः धूपैः सुरभिर्मित्रं प्रदीपावलिभिर्मुदा अर्चित्वा वेद्यताम्बूलं गां च स्वागतमब्रवीत् कुचैलं मलिनं क्षामं द्विजं धमनि सन्ततं देवी पर्यचरत् साक्षात् चामरविजनेन वै अन्तःपुरजनो दृष्ट्वा कृष्णेन अमलकीर्तिना विस्मितोऽभूत् अतिप्रीत्यावधूतं सभाजितं किमनेन कृतं पुण्यम् अवधूतेन भिक्षुणा श्रियायीनेन लोकेऽस्मिन् गर्हितेन अधमेन च योऽसौ त्रिलोकगुरुणा श्रीनिवासेन संवृतः पर्यङ्कस्तां श्रियं हित्वा परिष्पक्तो ग्रजो यथा कथया चक्रतुर्गाताः पूर्वा गुरुकुले सतो गो आत्मनोल्लिता राजन् करो कृत्य परस्परम् श्रीभगवानुवाच अभिब्रह्मन् गुरुकुलब्धदक्षिणाद समावृत्तेन तन्मज्ञ भार्योढा सदृशीन वा प्रायो गृहिषु गृहेषु ते चित्तम् अकामविहितं गता नैवातिप्रियसे विद्वन्न धनेषु विदितं हि मे केचित् कुर्वन्ति कर्माणि कामैः अगतचेतसः त्यजन्तः प्रकृतिर्देवी ताहं लोकसङ्ग्रहम् कच्चित् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यतः
द्विजो विज्ञाय विज्ञेयं तमसः पारमष्टुते स वै सत्कर्मणा साक्षात् द्विजातेरिह सम्भवः आद्योऽङ्ग यत्राश्रमिणामिताहं ज्ञानदो गुरुः नन्वर्तको विदा ब्रह्मण्ण वर्णाश्रमवतामिह ये मया गुरुणा वाचा तरन्त्यञ्जो भवार्णवम् नाहमिज्यादिभ्यान्तकसुपशमेन वा तुष्येयं सर्वभूतात्मा गुरुशुश्रूषया यथा अपि न स्मर्यते ब्रह्मण्ण वृत्तं निवसतां गुरो गुरुदारे श्रोतितानाम् इन्दनानयने क्वचित् प्रविष्टानारण्यम् अपर्तो सुमघद्विज वातवर्षम् अभूत् तीव्रं निष्ठुराः स्तनयत्नवः सूर्यश्चास्तं गतस्तावते तमसा चावृतादिशः निम्नं कूलं जलमयं न प्राज्ञायत किञ्चन वयं वृषं तत्र निहन्यमाहुरम्बु सम्प्लवे दिशो विदन्तोत परस्परं वने गृहीतहस्ताः परिबभ्रिमातुरागा एतद्विदित्वा उदिते रवोसान्दीपनिर्गुरुः अन्वेषमानो न शिष्यान् आचार्यः पश्यदातुरान् अहो हे पुत्रकायोऽयम् अस्मदर्थे अतिदुःखिताः आत्मा वै प्राणिना प्रेष्टः तन्मना धृत्यमत्पराः एतदेव हि सत्शिष्यैः कर्तव्यं गुरुनिष्कृतं यद्वै शुद्धभावेन सर्वार्थात्मार्पणं गुरो तुष्टो भोजश्रेष्ठाः सत्या सन्तु मनोरथाः छन्दांसि अयातयामानि भवन्त्विक परत्र च इत्थं विधानि अनेकानि वसतां गुरुवेश्वसो गुरोः अनुग्रहेणैव पुमान् पूर्णः प्रशान्तये इत्थं अनेकानि वसतां गुरुवेश्वसो गुरोः अनुग्रहेणैव पुमान् पूर्णः प्रशान्तये ब्राह्मणं वाच किमस्माभिरनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासो गुरावभूत् यस्य छन्दो अनेक आवपनं विभो श्रेयसां तस्य गुरुषो वासोऽत्यन्तविडम्बनम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीरामचरिते अशीतितमोऽध्यायः श्रीयरविन् सर्वत्र गोविन्दनं संकीर्तनं गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।